आनन्दः आत्मनः अतिरिच्यते षष्ठीनिर्देशात् इत्युक्तम्। षष्ठीनिर्देशः वर्तते आनन्दं ब्रह्मणो विद्वान् इति ब्रह्मणः आत्मनः आनन्दस्वरूपत्वं नास्ति इति प्रतिपादितं। किंच न मे साम्प्रतं किंचिदपि सुखं दुःखमेव तु सर्वात्मना ममेति सुखाभावे दुःखानुभवे च अनुसन्धीयमानस्य आनन्दरूपता स्यात्। प्रसिद्धं वाक्यं। तत्र सुखं नास्ति, दुःखमेव मम सर्वात्मना वर्तते इति कश्चित् अनुसन्धत्ते। एवञ्च दुःखात्मना अनुसन्धीयमानः आत्मा सर्वदा सुखस्वरूपः इति कथं वक्तुं शक्यते? अस्माकं मते स्वप्रकाश आनन्दरूपम् आत्मानम् अभ्युपगच्छताम् अस्माकञ्च एतावद् अविवादं सुषुप्तितुल्या मुक्तिरिति। केचन आत्मा स्वप्रकाश आनन्दरूपः इति वदन्ति। वयं तावत् स्वप्रकाश आनन्दरूपः आत्मा इति न वदामः। उभयोः एकत्र तु सम्मतिः वर्तते। मुक्तिः सुषुप्तितुल्या इति। कथं? स्वप्रकाश आनन्दरूपः आत्मा इति पक्षे अपि मुक्तौ ज्ञानं नास्ति। स्वप्रकाश आनन्दरूपः आत्मा अस्ति इत्येव उच्यते। वयं तावत् आत्मा स्वप्रकाश आनन्दरूपः न इति वदामः। मतद्वयेपि सुषुप्तौ यथा ज्ञानाभावः तद्वत् मोक्षेपि ज्ञानाभावः इत्यत्र विवादः नास्ति। संसार अननुवृत्ति मात्रं भिद्यते, अन्यत् सर्वं तुल्यं। सुषुप्तिकाले संसार अनुवृत्तिः भवति, मोक्षकाले संसार अनुवृत्तिः न भवति। मोक्षकाले संसार अनुवृत्तिः न भवति, सुषुप्तिकाले अपि ज्ञानं नास्ति, तथापि संसार अनुवृत्तिः वर्तते। सुप्तोत्थितः पुनः संसारी किल भवति इति। तथा च श्रुतिः अपि ता एताः प्रजाः अहरहर ब्रह्मलोकं यन्ति अहरहर गच्छन्ति इति। तत्र एताः प्रजाः अहरहः ब्रह्मलोकं गच्छन्ति यन्ति एतादृश वाक्यं नास्ति। छान्दोग्योपनिषद् वाक्यमिदम् अहरहर गच्छन्त्यः इत्येव वाक्यमस्ति। य अहरहर यन्ति अहरह आगच्छन्ति इत्यस्ति। तत्र ब्रह्मलोक शब्देन सुषुप्तिः उच्यते। ब्रह्मलोक शब्देन सुषुप्तिः उच्यते। तेन किम् आयाति? ब्रह्मलोक शब्देन सुषुप्तिः उच्यते चेत् ब्रह्मलोक तुल्या सुषुप्तिः इत्यर्थः। ब्रह्मलोको नाम मोक्षः, मोक्षतुल्या सुषुप्तिः इति लभ्यते। सुषुप्तिं ब्रह्मलोक शब्देन श्रुतिः वदति। सुषुप्तिं ब्रह्मलोक शब्देन श्रुतिः वदति। कथं सुषुप्तिः ब्रह्मलोकः भवति? ब्रह्मलोको नाम मोक्षः, मोक्षतुल्यत्वात् सिंहो माणवकः इतिवत् सुषुप्तिश्च अस्माकमपि गोचरः न च तत्र आनन्दानुभवः अस्ति इति व्यक्तमेतत्। सुषुप्तिः अस्माकं सर्वेषामपि विषयः। तत्र आनन्दानुभवः नास्ति इति स्पष्टं। सुषुप्तिवदेव मोक्षेऽपि आनन्दानुभवः नास्ति इति वक्तव्यम् इति वदति। किम् अत्र वक्तुम् इष्टम् इति पश्यन्तु। आत्मनः आनन्दः भवति, आत्मा आनन्दरूपः न भवति, ज्ञानानन्दस्वरूपः न भवति इति एतेषां मतम्। ज्ञानानन्दस्वरूपः आत्मा इति वदतः अभिप्रायः कः? आत्मा स्वप्रकाशः इति। तन्मतं तु अनेन खण्ड्यते। तत्र सुषुप्तिदृष्टान्तः एव मोक्षे उच्यते। मोक्षे सुषुप्तितुल्यत्वे उच्यते प्रायः सर्वैः दार्शनिकैः। सुषुप्तौ तु ज्ञानाभावः, मोक्षेपि ज्ञानाभावः। न सुषुप्तौ आत्मानन्दः वर्तते, मोक्षेपि आत्मानन्दः वर्तते इति तु वक्तुं न शक्यते। कुतः इति चेत् सुषुप्तौ आनन्दानुभवः अस्ति इति अस्माकम् अनुभवः एव नास्ति। सुखमहम् अस्वाप्सम् इति परामर्शस्य
अन्यादृश अर्थवर्णनं कृतम् अस्माभिः, अन्यादृश अर्थवर्णनं कृतम्। अतः अतः किं भवति, सुषुप्तौ आनन्दानुभवः नास्ति चेत् मोक्षेपि आनन्दानुभवः नास्ति। तर्हि मोक्षे आनन्दानुभवः नास्ति, आत्मा स्वतः आनन्दरूपः नास्ति। तर्हि किमर्थं तत्र प्रयतते मोक्षार्थम् इति चेत् दुःखपरिलोपात्, दुःखस्य अत्यन्तं प्रलयः भवति इति कृत्वा पुरुषार्थत्वं भवति, इष्टत्वं वर्तते। तत्र लिखितमस्ति न्यायभाष्ये, दुःखाभावाय घटमानः सुखमपि जहाति, मधु विष संपृक्त अन्न भोजनं तत्र दृष्टान्ततया उक्तम्। लोके सुखं दुःखानुषक्तमेव दृश्यते, सुखं दुःखानुषक्तमेव दृश्यते। सुखम् अस्माकम् अपेक्षितम् इति चेत् तर्हि दुःखमपि त्यक्तुं न शक्यते इति स्थितिः। तत्र ब्रह्मलोकशब्दस्य ब्रह्मैव लोकः ब्रह्मलोकः इति कर्मधारय समासः उच्यते। ब्रह्मैव लोकः ब्रह्मलोकः इति कर्मधारय समासः उच्यते निषादस्थपति न्याये अधिकरण न्यायेन। वेदान्तिनः तथैव वदन्ति। एते वदन्ति ब्रह्मलोक शब्दः सुषुप्तिपरः इति वदन्ति। अहरहर ब्रह्मलोकं गच्छन्ति इत्युक्ते अहरहः ब्रह्मलोकं गच्छन्ति तस्य कोऽर्थः सुषुप्तिं गच्छन्ति इत्यर्थः। प्रतिदिनं तदेव किल, प्रतिदिनं सुषुप्तिरेव किल भवति, प्रतिदिनं सुषुप्तिं गच्छन्ति इति व्याख्यानं कृतमस्ति। वेदान्तिनस्तु ब्रह्मैव लोकः ब्रह्मलोकः ब्रह्म सति सम्पद्य न विदुः इति उच्यते किल। सति सद्विद्यायां वर्तते किल, तदेव स एव अर्थः अत्र उच्यते। परन्तु इदं वाक्यम् अष्टमप्रपाठके अस्ति, सद्विद्या तावत् षष्ठप्रपाठके वर्तते। अस्तु, एतेषां व्याख्यानमिदमेव भवति। सुषुप्तिं ब्रह्मलोकशब्देन वदन्ति इति। अतः ब्रह्मलोकं गच्छन्ति इत्युक्तौ सुषुप्तिं गच्छन्ति इत्यर्थः इति उक्तः। सुखलोपात् अपुरुषार्थत्वमपि इति चेत् सुखलोपः भवति, अतः पुरुषार्थत्वं नास्ति इति वदामो वा इति चेत् नैवमल्पं हि संसारे सुखं तदपि सूरयः बहुप्रयाससाध्यत्वात् दुःखमेव अनुजानते। तत्र अल्पं संसारे सुखं यदस्ति तदपि बहुप्रयाससाध्यं, बहुप्रयाससाध्यम् इति कृत्वा दुःखमेव सूरयः अनुजानते, इदं दुःखमित्येव अनुजानते। जन्म मृत्यु जरा व्याधि दुःखान्यनुदितम् अनुदिनं नृणां स्वयमेव विना निपतन्ति सहस्रधा। तत्र जन्म मृत्यु जरा व्याधि दुःखानि अनुदिनं नृणां स्वयमेव निपतन्ति। जन्म मृत्यु जरा व्याधि दुःखम एतत् सर्वमपि अस्माकं प्रयत्नं विना सहस्रधा निपतन्ति, प्रयत्नान् विना सहस्रधा निपतन्ति। विहिता करणात् नित्यं प्रतिषिद्ध निषेवणात्। तत्र विहितस्य अकरणं प्रतिषिद्धस्य करणं यद् उभयं किं करोति, महदामुष्मिकं दुःखं यन्नरैः नैव गम्यते। अतः यावत्पर्यन्तं जनाः विहितं न कुर्वन्ति, अविहितं च कुर्वन्ति, निषिद्धं च कुर्वन्ति, विहितं न कुर्वन्ति, प्रतिषिद्धं च कुर्वन्ति, तैः कदापि महत् आमुष्मिकं दुःखं यन्नरैः नैव गम्यते। बहुदुःख परिष्वक्तं यन्नाम स्वल्पकं सुखं, महद आमुष्मिकं दुःखं यत् नरैः नैव गम्यते। महद आमुष्मिकं सुखम् इति वा पाठः स्यात्? कः पाठः अस्ति? विहित करणात् महद आमुष्मिकं दुःखम् इत्येव अस्ति। दुःखम् इत्येव महद आमुष्मिकं दुःखं यत् नरैः नैव गम्यते। तत्र वदति एवमर्थवर्णस्य विहित अकरणात्, तेन तत्र विहित अकरणात् प्रतिषिद्ध विहित अकरणात् महद आमुष्मिकं दुःखं यत् नरैः नैव गम्यते। तत्र किं भवति, विहित अकरणात् नित्यं प्रतिषिद्धकरण निषेवणात् महत् आमुष्मिकं नरकरूपं दुःखं
भविष्यति तत् नरैः नैव गम्यते तादृशं दुःखं नरैः नैव गम्यते नाम नरकः अस्य न भवति बहु दुःख परिष्वक्तं यन्नाम स्वल्पकं सुखं बहु दुःख युक्तं स्वल्पं सुखं तत् सुरापानादि सुखवत् वर्जनीयम् अयम् आशयः तत्र विहित अकरणात् निषिद्ध करणात् अस्य नरको भविष्यति नरकः भविष्यति सः नरकः नरैः नैव गम्यते कुतः न गम्यते अयं तु विहितं करोति निषिद्धं तु वर्जयति तथापि यत् सुखं भवति बहु दुःख परिष्वक्तं यत् नाम स्वल्पकं सुखं सुरापानादि सुखवत् वर्जनीयं विवेकिना यत्किमपि सुखं भवति किल स्वर्गसुखम् इति मन्यताम् तत् सुरापानादि सुखवत् विवेकिनः वर्जयन्ति सुरापानादिना यत् सुखं भवति तत् यथा वा बहु दुःखयुक्तं वर्जनीयम् तद्वत् स्वर्गादि सुखमपि बहु दुःखयुक्तं सुखरूपमपि वर्जनीयम् एवं भूतेऽपि संसारे ये रक्ताः मृग सुखतृष्णया न तेषाम् अधिकारोऽस्ति मुक्तिशास्त्रे कथञ्चन स्पष्टमस्ति एवं भूतेऽपि संसारे स्वर्गादि सुखयुक्ते संसारे ये रक्ताः सुखतृष्णया न तेषाम् अधिकारोऽस्ति मुक्तिशास्त्रे कथञ्चन नास्ति अकृतः कृतेन इत्युक्तं किल पूर्वं तत्र नास्ति अकृतः कृतेन इति अत्र उक्तं वा तत्र अत्र इदं नास्ति अकृतः कृतेन इति वाक्यम् अत्र नास्ति तत्र यद् नित्यपुरुषार्थः कर्मणा प्राप्तुं न शक्यते इति मुण्डके वर्तते संसारात् नास्ति कृते मुण्डके वर्तते तद्वाक्यं पूर्वम् अनेन लिखितं वा इति नयन् अस्मि अत्र तत्र किं भवति अहं तत्र यामुनाचार्याणां सिद्धित्रयमपि पाठयन् अस्मि तत्र भाट्टमतमेव प्रवर्तते भाट्टमतम् अस्मिन् विषये भाट्टमतमपि प्रवर्तते अतः एकः विषयः मया पाठ्यते ग्रन्थद्वये एकमेव प्रकरणं पाठ्यते अतः तत्र वर्तमानं तत्र उपात्तं वाक्यम् अत्र अस्ति इति मया भ्रान्तं चिन्ता नास्ति विषयः अयमेव अस्ति तत्र एवं भूतेऽपि संसारे ये रक्ताः सुखतृष्णया न तेषाम् अधिकारोऽस्ति मुक्तिशास्त्रे कथञ्चन संसाराद् उद्विजन्ते ये दृष्टलोकपरावराः ये तावत् संसाराद् उद्विजन्ते उद्वेगं प्राप्नुवन्ति दृष्टलोकपरावराः तत्र कथं विग्रहः इत्युक्तौ दृष्टः लोकस्य परे अवराश्च यैः लोकस्य परावरलोकः इति स्यात् लोकपरावराः इत्यस्ति परे अवराः अथवा एवं कुर्मः परे अवराः दृष्टाः यैः ते दृष्टलोकपरावराः लोकशब्दः वर्तते किल लोकशब्दः किं षष्ठ्यन्तः उत प्रथमान्तः तु भवितुं नार्हति पूर्वनिपातायोगात् परे अवराश्च ये लोकाः इत्युक्तौ परावरलोकाः इति स्यात् लोकस्य उत्कृष्टाः ये ते अवरत्वेन दृष्टाः कैश्चित् लोके यद्यद् उत्कृष्टमिति चिन्त्यते तत्सर्वम् अवरत्वेन चिन्त्यते तैः तेषां तैव खलु मुच्यन्ते न तु यः प्राकृतो जनः प्रकृत्या नीयमानः जनः न मुच्यते तेषामेव अपवर्गाख्यः पुरुषार्थो महात्मनां तेषामेवाधिकारश्च मुक्तिशास्त्रे मनीषिणां तत्त्वज्ञानवतां तेन अभावात्मकत्वेपि मुक्तेः न अपुरुषार्थता तत्र मुक्तिः यद्यपि अभावात्मिका अस्माकं मते
आनन्दरूपा नास्ति तथापि पुरुषार्थत्वं वर्तते सुखदुःखोपभोगो हि संसार इति शब्द्यते तयोः अनुभोगं तु मोक्षं मोक्षविदो विदुः सुखदुःख उपभोगः संसारः सुखदुःख अभावः सुखदुःख अन्यतरा भावः सुखदुःख अन्यतर अनुभवा भावः मोक्षः श्रुतिरपि एतमेवाह भेदं संसार मोक्षयोः श्रुतिरपि अमुमेव विषयं वदति न वै सशरीरस्य सतः प्रियाप्रिययोः अपहतिरस्ति इति वाक्यमस्ति किल अशरीरं वावसन्तं प्रियाप्रिये स्पृशतः इति न वै सशरीरस्य प्रियाप्रियविहीनता अशरीरं वा वसन्तम् अशरीरं वा वसन्तम् इति अस्ति किल अत्र अशरीरं वा वसन्तम् इति छेदः सन्तं स्पृशतो न प्रिया प्रिये श्रुत्यर्थः तथैव श्लोकितः आनन्दात्मकम् आत्मानं ये वदन्ति स्वयं प्रभं ये तावत् आत्मा आनन्दस्वरूपः स्वयं प्रकाशः इति वदन्ति तन्मतेऽपि च संसारात् मुक्ते एतावतीभिदा ये तावत् आनन्दात्मकत्वं वदन्ति तेषां मतेऽपि संसारस्य मुक्तेश्च एवमेव वैलक्षण्यं वक्तव्यम् आत्मा हि आनन्दरूपोऽसौ संसारेऽपि प्रकाशते आत्मा आनन्दरूपः स संसारेऽपि प्रकाशते मुक्तापि प्रकाशते तर्हि तावानेव स मोक्षेऽपि नाधिक्यं तस्य किञ्चन तर्हि मोक्षे कः भेदः आनन्दस्वरूपः आत्मा इदानीमपि प्रकाशते मोक्षेऽपि प्रकाशते को भेदः अथ संसारवेलायाम् आनन्दो न प्रकाशते संसारवेलायाम् आनन्दः न प्रकाशते इति न हि अप्रकाशनं युक्तं स्वयं प्रकाशस्य स्वप्रकाशस्य वस्तुनः यः आत्मा इति वदति संसारवेलायां न प्रकाशते इत्युक्तौ स्वप्रकाशस्य वस्तुनः परप्रकाश्य घटपटादिः कदाचित् प्रकाशते कदाचित् न प्रकाशते स्वप्रकाश आत्मा संसारवेलायां न प्रकाशते इति कथं वक्तुं शक्यते यद्यसौ न प्रकाशेत किं तर्हि अन्यत् प्रकाशते इदानीम् आत्मा संसारदशायां न प्रकाशते तर्हि किं प्रकाशते आत्मस्वरूपं प्रकाशते आनन्दः न प्रकाशते इति चेत् ननु च आनन्द एव तत् आत्मापेक्षया अन्यः आनन्दः अस्ति वा भवतां मते आत्मा आनन्दस्वरूपः इत्युक्त्वा आनन्दस्वरूपः आत्मा न प्रकाशते इत्युक्तौ आत्मैव न प्रकाशते इति किल अर्थः तच्चेत् प्रकाशते नूनम् आनन्दोऽपि प्रकाशते आत्मा प्रकाशते चेत् संसारदशायाम् आनन्दः प्रकाशते इत्येव वक्तव्यम् न प्रकाशते चेत् संसारदशायाम् आनन्दस्य प्रकाशः नास्ति इत्येव भवति तेन शब्दादिविषयजन्ययोः सुखदुःखयोः निवृत्तिरेव संसारात् अपवर्ग इति यते तत्र शब्द स्पर्श रूप रसगंध रूपाः विषयाः तद्विषयजन्यं यत् सुखं दुःखं वा तयोः निवृत्तिरेव अपवर्गः संसारात् अपवर्गो नाम वैषयिक सुखदुःखयोः निवृत्तिः ततश्च सुखलोपेन मुक्तेर्न पुरुषार्थता सुखलोपः भवति अतः मुक्तिः पुरुषार्थः न भवति इति भवता पृच्छते यदि अस्माकं मते सुखलोपेन मोक्षे दुःखं नास्ति सुखमपि नास्ति सुखं न भवति इति कृत्वा मोक्षः अपुरुषार्थः इति मोक्षः अपुरुषार्थः इति यदि उच्यते तर्हि यद्यस्माकं भवेत् तर्हि तुल्यैषा भवतामपि तुल्यमिदं कुतः भवतामपि तत् सुखहानिमतस्तस्य भूयो दुःख विवर्जनात् मोक्षस्य पुरुषार्थत्वम् आवयोः उभयोः समम् तत्र किं भवति सुखस्य लोपः भवतापि वक्तव्यः सुखलोपेन मुक्तेः न पुरुषार्थता यदि अस्माकं भवेत् भवता तुल्या एषा भवति कुतः भवतामपि शब्दादि विषयजन्य सुखमस्ति वा मोक्षे नास्ति शब्दादि विषयजन्य सुखं दुःखं च मोक्षे नास्ति इति भवतापि वक्तव्यं तर्हि तुल्यत्वमेव वर्तते शब्द तत्र पश्यतु
स्वरूप आनन्दः स्वरूपम् आनन्दरूपम् इति तु वक्तुं न शक्यते। तथा सति इदानीमपि तदस्ति। विषयजन्यसुखं दुःखं च नास्ति मोक्षे इत्युक्ते तत् उभयोरपि इष्टं। तत् उभयोरपि इष्टं। सुखदुःखविहीनोतः मुक्तः स्वस्थः अवतिष्ठते। मुक्तः सुखदुःखहीनः अतः मुक्तः स्वस्थः अवतिष्ठते। स्वस्थः नाम स्वस्य यद् रूपं तेन रूपेण वर्तते इत्यर्थः। स्वस्थः नाम स्वस्य यद् रूपं किं भवति, सुखदुःख अन्यतररहित रूपम् अस्ति, तेन रूपेण सः तिष्ठति। पाषाणकल्पः मोक्षः इत्युच्यते किल। किमिदं स्वस्थ इति? किं नाम स्वस्थत्वं? ये हि आगमापायिनः धर्माः बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्माधर्म संस्काराः तान् अपहाय यदस्य स्वं नैजं रूपं ज्ञान शक्ति सत्ता द्रव्यत्वादि तस्मिन् अवतिष्ठते इत्यर्थः। तत्र ये हि आगमापायिनो धर्माः, आगमापायिनः धर्माः भवन्ति। धर्मः बुद्धिः, धर्मः नाम तस्य किमुच्यते, धर्मः नाम पुण्यं न, धर्मः नाम गुणः। बुद्धिः सुखं दुःखम इच्छा द्वेषः प्रयत्नः धर्मः अधर्मः संस्कारः एते सर्वे आगमापायिनः आगच्छन्ति नश्यन्ति। ते सर्वे मोक्षदशायां नास्ति न सन्ति। नैजं रूपं ज्ञान शक्ति सत्ता द्रव्यत्वादि तस्मिन् अवतिष्ठते। एतस्य स्वं नैजं रूपं ज्ञान शक्ति सत्ता द्रव्यत्वादि तस्मिन् अवतिष्ठते। ज्ञान शक्ति सत्ता द्रव्यत्वादि तस्मिन् अवतिष्ठते। यदि तु संसारावस्थायाम् अविद्यमानोऽपि आनन्दः मुक्तावस्थायां जन्यते इत्युच्यते। ततः जनिमत्वाद् अनित्यो मोक्षः। अयम् आनन्दः संसारावस्थायां नास्ति मुक्तावस्थायां जन्यते इति यदि उच्यते तर्हि जनिमत्वाद् अनित्यः मोक्षः स्यात्। मोक्षः जन्यते, यद् जन्यते यः भावः जन्यते, यः भावः जन्यते सः अनित्यः एव भवति किल। जन्यस्य भावस्य नाशः अपेक्षितः। केन चासौ अनुभाव्यः? तत्र अयम् आत्मा केन अनुभाव्यः? न हि स्वप्रकाशत्वं कस्यचित् सम्भवति इत्युक्तं। स्वप्रकाशत्वं तु स्वप्रकाशत्वं युक्तियुक्तं नास्ति इत्युक्तं। प्राभाकरमत खण्डने स्वप्रकाशं किञ्चित् वस्तु नास्ति। तर्हि संसारावस्थायाम् अविद्यमानः आनन्दः मुक्तिदशायां जन्यते इत्युच्यते किल। केन अयम् अनुभाव्यः? केन अनुभाव्यः नाम केन इन्द्रियेण इत्यर्थः। केन इन्द्रियेण? इन्द्रियाणि न सन्ति किल, पूर्वमेव उक्तमिदं। मनसा अनुभवः भवतु। मनः नित्यं किल। मनः नित्यम् इति चेत् न च मनसा अनुभवः सम्भवति इति। मुक्तस्य मनसः अभावात् अमनस्कत्वश्रुतेः इत्युक्तम्। अमनाः इति मुक्तस्य अमनस्कत्वम् उक्तम्। अतः मनसा अनुभवः सम्भवति इति वक्तुं न शक्यते। अत एव नित्योऽप्यानन्दः संसारदशायाम् अभिभूतत्वात् अननुभूतोऽपि मुक्तौ अभिभवे निवृत्ते मनसा अनुभूयते इत्येतदपि निरस्तम्। अयं नित्यः आनन्दः संसारदशायाम् अभिभूतः अतः अननुभूतः। अभिभूतः तस्माद् अननुभूतः। अस्माकं गृहे रत्नमस्ति, उत्कृष्टं रत्नमस्ति इति मन्यते। तद् रत्नं तावत् केनचित् अभिभूतं वर्तते, नाम मृदादिभिः आच्छादितं वर्तते। अयमिदं रत्नं न जानाति। कदाचित् मृदादिकम् अपनीय पश्यति, इदं रत्नं पश्यति चेत् तदानीम् अनुभूयते किल। इति चेत् तथापि वक्तुं न शक्यते। इन्द्रियाणि न सन्ति मुक्तिकाले, मनः अपि नास्ति। अमनस्कत्वश्रुतेः कथं मोक्षदशायाम् आनन्दम् अनुभवेत्? किञ्च सुखविशिष्ट आत्मानुभवः पुरुषार्थः न सुखमात्रानुभवः।
सुखमात्र अनुभवः न पुरुषार्थः, सुखविशिष्ट आत्मनः अनुभवः, अहं सुखी इति अनुभवः, न च मुक्तौ आत्मानुभवः सम्भवति। ज्ञायते वा? तत्र केवलं सुखस्य अनुभवः, केवलं सुखस्य अनुभवः न मोक्षः, सुखविशिष्ट आत्मानुभवः, मुक्तौ आत्मानुभवः न भवति इति शास्त्रं वदति। विज्ञातारम् अरेकेन विजानीयात् इति कण्ठेनैव श्रुत्या निषिद्धत्वात्। विज्ञातारम् अरे केन विजानीयात्, कुतः एवम् उक्तं? ज्ञायते? भूत अनुविनश्यति इत्युक्तं किल। एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति इति इत्यत्रैव विज्ञातारम् अरेकेन विजानीयात् इत्यस्ति। कोऽर्थः? कोऽर्थः इति चेत् आत्मानुभवः मोक्षे नास्ति, न प्रेत्य संज्ञास्ति। एतेषां रीत्या व्याख्यानं तथैव। मोक्षकाले प्रेत्य, मोक्षकाले संज्ञा नास्ति, ज्ञानमेव नास्ति, आत्मनः ज्ञानमेव नास्ति किल इति व्याख्यातम् अस्माभिः। अलं वारे इदं विज्ञानाय इति श्रुत्या विज्ञानशब्दस्य अस्माभिरेव उक्तमस्ति। तर्हि विज्ञानं सर्वदा वर्तते इत्यस्य विज्ञानशक्तिः सर्वदा वर्तते इति अस्माभिः व्याख्यानं कृतं। विज्ञानशब्दस्य शक्तिपरत्वं व्याचक्षाणया श्रुत्या मुक्तौ शक्तिमात्रम् अवतिष्ठते, न ज्ञानमिति व्यक्तमेव उक्तमिति श्रुतिविरुद्धं मुक्तस्य विज्ञानम् अशक्यम् अभ्युपगन्तुं। श्रुतिविरुद्धं विज्ञानं तु सर्वदा अस्ति इत्यस्य विज्ञानशक्तिरस्ति इत्यर्थः। यतः श्रुतिः कंठतः मुक्तिकाले विज्ञानं नास्ति इति वदति, विज्ञानं नास्ति इति वदति कंठतः इति। न हि अस्या श्रुतेः प्रिया प्रिय अस्पर्श श्रुतेश्च तत्त्वकथनं मुक्त्वा कथंचित् अन्यपरत्वं संभवति, न वै सशरीरस्य सतः इति श्रुतिः। विज्ञातारम् अरेकेन विजानीयादिति श्रुतिः। तयोः श्रुत्योः यथाश्रुतार्थं त्यक्त्वा अन्यार्थपरत्वं न युक्तम् अस्ति। तत्र अस्माकं सिद्धान्ते तु एवम् उच्यते, सुखदुःखे न भवतः इत्युक्तौ प्राकृतसुखदुःखे न भवतः। तत्र आत्मनः यः स्वाभाविकः आनन्दः स तावत् तदानीम् आविर्भूतः भवति इति उच्यते। परन्तु यथाश्रुतार्थं परित्यज्य एवम् अर्थवर्णनं न कर्तव्यम् इति एते वदन्ति। विज्ञानश्रुतयश्च शक्तावेव विज्ञानोपचारं कुर्वन्ति प्ररोचनार्थतया उपपन्नम् इति उपपन्नं पूर्वमेव उक्तं। तत्र विज्ञानश्रुतयः, तत्र न विज्ञातुर्विज्ञातेर्विपरिलोपो विद्यते इत्यादि श्रुतेः विज्ञानशक्तिपरत्वमेव, विज्ञानशक्तिः न लुप्यते इत्येव अर्थः तत्र स्वीकर्तव्यः। विज्ञानशक्तेः विषये विज्ञान उपचारः क्रियते। किमर्थं? प्ररोचनार्थं नाम विज्ञानशक्तिः नित्या इति कथनार्थं विज्ञानं नित्यम् इत्येव उच्यते। तत्र इदानीं वयं वदामः किल, अयं सुषुप्तावपि पृच्छते चेद् वदति, कोऽर्थः? सुषुप्तो वदति वा सः पृच्छते चेत्? परन्तु तथा प्ररोचना क्रियते, स्तुतिः क्रियते। युक्तञ्चैतत् एवम् आनन्दश्रुतयोपि पुरुषार्थत्व सामान्यात् सुखत्व उपचारेण प्ररोचनार्थतया प्रवृत्तः। मोक्षे आनन्दश्रुतिः वर्तते, मोक्षः आनन्दरूपः इति आनन्दश्रुतिः वर्तते। एते आनन्दश्रुतयः अपि तत्र अभावे दुःखाभावे सुखत्व उपचारेण प्रवृत्ताः, प्ररोचनार्थतया पुरुषार्थत्व सामान्यात्। यथा सुखं पुरुषार्थः तथा दुःखाभावोऽपि, आत्यन्तिक दुःखाभावोऽपि पुरुषार्थ एव। आत्यन्तिक दुःखाभावोऽपि पुरुषार्थ एव। अतः पुरुषार्थत्वं सुखे यथा वर्तते तत्रापि अस्ति इति कृत्वा दुःखाभावं सुखम् इति श्रुतिः वदति, प्ररोचनार्थं वदति। युक्तं चैतत् वचनयोर्विरोधे अन्यतो निर्णयः इति। तत्र वचनयोर्विरोधे अन्यतः निर्णयः। कथं विरोधः? विरोधश्च अत्र आनन्द प्रियाभाव वचनयोः न प्रिये स्पृशतः।
प्रियाभावः तत्र उच्यते। अन्यत्र आनन्दः उच्यते, आनन्दी भवति इति आनन्दः उच्यते। तयोः वचनयोः विरोधः वर्तते। तर्हि अन्यतः निर्णयः कर्तव्यः। न च अभाववचनं वैषयिकाभिप्रायं। तत्र सुखं नास्ति इत्यस्य कोऽर्थः? वैषयिकसुखं नास्ति इति अर्थः इति वक्तुं न शक्यते। कुत्र अस्ति? न च अभाववचनं वैषयिकाभिप्रायम् इतरत्तु स्वाभाविकाभिप्रायम् इति शक्यं वक्तुं न। प्रिया प्रिये इति प्रियं नाम सुखं, वैषयिकसुखं नास्ति इत्यर्थः। आनन्दः अस्ति इति वचनमस्ति किल, आनन्दः अस्ति इति वचनमस्ति किल, स्वाभाविक आनन्दः अस्ति इत्यर्थः इति व्यवस्था कर्तुं शक्यते किल। मया उक्तं किल, वेदान्तिनः तथैव वदन्ति, उभयथापि सामान्य उपादानात् अत्यन्त समान विषयत्वात्। तत्र वदति सामान्य विशेष भावः कथं भवति? अत्र सामान्य विशेष भावः कथं भवति? प्रियमेव नास्ति इत्युच्यते, प्रियम् अस्ति इत्युच्यते। यदि वैषयिक प्रियं नास्ति इति उक्तं चेत् अत्र आनन्दः अस्ति इत्यस्य स्वाभाविक आनन्दः अस्ति इति व्याख्यानं कर्तुं शक्यते। अथवा अत्र आनन्दशब्द स्थले स्वाभाविक आनन्दः इति शब्दः यदि अस्ति तर्हि प्रियं नास्ति इति पदस्य वैषयिक प्रियं नास्ति इति व्याख्यानं कर्तुं शक्यते। उभयत्रापि सामान्य शब्दः एव वर्तते, सामान्य शब्दः एव। इतरत्तु यथाश्रुतमिति न्याय्यं। तस्मात् सुखदुःखादि समस्त वैशेषिक आत्मगुणोच्छेदः मोक्षः। वैशेषिक आत्मगुणोच्छेदः मोक्षः। तत्र वैशेषिक इत्यस्ति किल, अयं तु वैशेषिकमतमेव स्वीकृतवान् इति भाति। यतः वैशेषिक इति शब्दः वैशेषिकाणामेव भवति, अन्येषां नास्ति। तत्र विशेषगुणाः केचन, रूपं गन्धो रसस्पर्श स्नेहः सांसिद्धिको द्रवः बुद्ध्यादिभावनान्ताश्च शब्दो वैशेषिकाः गुणाः इति केचन वैशेषिकाः विशेषगुणाः भवन्ति। तेषां विशेषगुणानाम् आत्यन्तिक उच्छेदः, आत्मनिष्ठानां सुखदुःखादीनां विशेषगुणानाम् अत्यन्तोच्छेदः मोक्षः इति वदति। इदमेव वैशेषिकमते उच्यते, तदेव लिखितमस्ति। सुखदुःख उच्छेदश्च धर्माधर्मयोरुच्छेदात्। सुखदुःखे कुतः उच्छिद्येते? धर्माधर्मयोः उच्छेदात्। एवं किल, तत्र धर्माधर्मौ न भवतः चेत् तत्र अनावृत्तिशब्दात् अनावृत्तिशब्दात् इत्यस्ति किल, तत्रापि इदमेव उच्यते। धर्माधर्मयोः अभावे पुनरावृत्तिः कथं भवति? उत्पाद्यानाञ्च काम्य अनुष्ठान निमित्तानां धर्माणां तद् अनुष्ठानेन अनुत्पादात्। सम्यक् वदति, पश्यन्तु। तत्र अयं तु स्वकीय सिद्धान्तम् उपनिषद अनुसारेण एव वदति। तर्हि धर्माधर्मयोः अत्यन्त लोपः इत्युच्यते किल। कथं लोपः इति प्रश्नः भवति। तत्र आनौ तु उपायन शब्दशेषत्वात् किम् अस्ति? आनौ तु उपायन शब्दशेषत्वात् कुशात् शब्दस्तुत्यपगानवत् तदुक्तम् इत्यस्ति किल। एतादृश सूत्राणि तत्र तदधिकम उत्तरपूर्वाघयोरश्लेष विनाशौ इतरस्याप्येव संश्लेषः पातयतु बहूनि सूत्राणि सन्ति। तेषु सूत्रेषु किम् उच्यते? तत्र कथं धर्माधर्मयोः अश्लेषः विनाशः इत्यादिकं तत्र उच्यते किल। अयमपि अत्र प्रतिपादयति, पश्यन्तु। तत्र धर्माधर्मयोः उच्छेदः कथम्? उत्पन्नानां धर्माधर्माणाम् उपभोगेन धर्माधर्मौ उत्पन्नौ, तर्हि उपभोगेन तयोः नाशः। धर्माधर्मयोः उपभोगेन नाशः ज्ञातं वा? धर्माधर्माणाम् उपभोगेन उत्पन्नानां धर्माधर्माणाम् उपभोगेन नित्य नैमित्तिकर्मानुष्ठानेन आत्मज्ञानेन च विरोधात्। एवं किल, नित्य नैमित्तिकर्मानुष्ठानं करोति। नित्य नैमित्तिकर्मानुष्ठाने सति किं भवति? नित्य नैमित्तिकर्मानुष्ठानेन कोऽपि उपभोगः न भवति। नित्य नैमित्तिकर्मानुष्ठानेन कोऽपि भोगः न भवति। आत्मज्ञानम् एवञ्च नित्य नैमित्तिकर्मानुष्ठानम् आत्मज्ञानम् एकत्र तद् धर्माधर्मौ अपरत्र तद् विरोधः भवति। धर्माधर्माणां
उपभोगः धर्माधर्माणाम् उपभोगः यदा भवति तदा नित्यनैमित्तिकर्मानुष्ठानम् आत्मज्ञानं च न भवति। आत्मज्ञानं च तत्र ये तावत् श्रूयताम् धर्माधर्माः सन्ति। धर्माधर्माः उत्पन्नाः तेषां तावत् उपभोगः भवति वा न भवति। आत्मज्ञानेन नित्यनैमित्तिकर्मानुष्ठानेन विरोधः वर्तते। उपभोगेन एवं स्वीकुर्मः, एवम् अर्थवर्णनं भवतु। तत्र धर्माधर्मयोः उच्छेदः कथं भवति इति चेत् धर्माधर्मयोः उच्छेदः कथं भवति इति चेत् अयं धर्माधर्मानुष्ठानं कृतवान्, धर्माधर्मौ उत्पन्नौ, तयोः धर्माधर्मयोः किं फलम्? उपभोगः भवति, उपभोगः फलं भवति, उपभोगः भवति। अथवा आत्मज्ञानं भवति चेदपि उच्छेदः भवति। धर्माधर्मौ उत्पन्नौ धर्माधर्मौ, तर्हि किं भवति? फलम् अनुभोक्तव्यं। फलं नानुभोक्तव्यं चेत् किं कर्तव्यं? नित्यनैमित्तिकर्मानुष्ठानम् आत्मज्ञानं च यदि सम्पाद्यते तर्हि फलं न भवति। तदमाचार्य प्रारब्धम् अवश्यं भवति खलु? प्रारब्धविषये नोच्यते। धर्माधर्मौ उत्पन्नौ चेत् प्रारब्धकर्म नास्ति वा? न, प्रारब्ध इति न, सामान्यतः धर्माधर्मौ उत्पन्नौ पुण्यं पापं च जातम् इति मन्यते। पुण्यस्य पापस्य फलं तु अस्माभिः अनुभोक्तव्यम्। बहु पुण्यं पापं च भवति चेत् किं कुर्मः? आत्मज्ञानं सम्पाद्यते चेत् आत्मज्ञानं प्रारब्धं चेत् अनुभोक्तव्यं। प्रारब्धभिन्नमपि तत्र धर्म पुण्यं पापं च भवति किल, सञ्चितं भवति। तत् किं भवति? तत्सर्वं गच्छति। तत्सर्वम् आत्मज्ञानेन नित्यनैमित्तिककर्मानुष्ठानेन नित्यनैमित्तिकैरेव कुर्वाणः दुरितक्षयं ज्ञानञ्च विमलीकुर्वन् इति अस्ति किल। तत्र तथा गच्छति। धर्माधर्मौ नोत्पन्नौ, उत्पाद्याः धर्माधर्माः नोत्पद्यन्ते। कथं? काम्य अनुष्ठानेन धर्माधर्मौ जायेते। काम्य अनुष्ठानेन स्वर्गाद्यर्थं यागादिकं क्रियते, तदानीं धर्माधर्मौ जायेते किल, परन्तु अनुष्ठानमेव न क्रियते। स्वर्गाद्यर्थं काम्यानुष्ठानं न क्रियते चेत् धर्माधर्मो नोत्पद्येते एव। विहित अकरण प्रतिषिद्ध अनुष्ठान निमित्तानां च अधर्माणां, तर्हि विहित अकरणं प्रतिषिद्धकरणं तेन अधर्माः भवन्ति। ते अधर्माः विहित अनुष्ठानेन प्रतिषिद्ध अकरणेन च परिह्रियन्ते। यतः इतः परं विहित अकरणं प्रतिषिद्ध करणं यदि न क्रियते, इतः परं ते अधर्माः न जायन्ते, ते अधर्माः जायन्ते। पूर्वं ये कृताः अधर्माः विहित अकरणादिना लब्धा, ते तावत् नित्यनैमित्तिकर्मानुष्ठानेन आत्मज्ञानेन च गच्छन्ति। असति शरीरारम्भे पूर्वशरीर निपाते च अशरीरः अवस्थितः। तर्हि शरीरारम्भार्थं यद्यद् अपेक्षितं अस्य नास्त्येव। केचन धर्माधर्माः उत्पन्नाः, ते आत्मज्ञानेन गताः। केचन धर्माधर्माः नोत्पद्यन्ते, अतः क्लेशः नास्ति। केचन अधर्माः विहितकरणेन प्रतिषिद्ध अकरणेन च न भवन्त्येव। तर्हि शरीरमेव शरीरारम्भ हेतुभूतं पुण्यं पापं वा नास्ति चेत् तत्र अन्तिमशरीरं यदस्ति तच्छरीरं गच्छति, नूतनशरीरं न भवति चेत् अयं स्वस्थः भवति, मुक्तः भवति। अशरीरः अवस्थितः मुक्तः, इदमेव स्वस्थत्वम् इति। इतः परं तत्र स्वमते आगच्छति, तत्र आत्मज्ञानं तावत्
कृत्वर्थं किल आत्मज्ञानं कृत्वर्थम् इति तत्र उक्तमस्ति। यतः देहातिरिक्तः आत्मा अस्ति इति ज्ञायते चेदेव जनाः कर्तुनुष्ठानं कुर्युः। सत्यं पुरुषार्थमपि च तत् संयोगभेदात् इदं पुरुषार्थमपि भवति। संयोगपृथक्त्वन्यायः संयोगपृथक्त्व इति शब्दार्थः मया उक्तः भाटदीपिकायां। तत्र तु संयोगपृथक्त्वं नाम फलसंयोगपृथक्त्वम् इति सर्वे चिन्तयन्ति, तथा न, विधिभेदः इत्यर्थः। विधिवाक्यद्वयमस्ति। किं कृत्वर्थत्वेन आत्मज्ञानं केनचित् विधिना ज्ञायते, अनन्तरं पुरुषार्थत्वेन आत्मज्ञानं केनचित् विधिवाक्येन ज्ञायते। यत्तावत् अविनाशी वा अरे अयमात्मा इत्यादिना शरीराद् व्यतिरिक्त नित्यात्मस्वरूप सद्भाव ज्ञानं तत् पारलौकिक फलकर्मानुष्ठान औपैकत्वात् कर्मज्ञानवदेव सामर्थ्यतः कृतसंयोगात् कृत्वर्थं। अविनाशी वा अरे अयमात्मा इति वाक्यमस्ति। शरीराद् व्यतिरिक्तं नित्यम् आत्मस्वरूपम् अस्तीति बोधयति। तत् पारलौकिक स्वर्गादि फलं यदस्ति तद् तादृश स्वर्गादि फलक कर्मानुष्ठान औपैकत्वात् तादृश कर्मानुष्ठान औपैकं वर्तते। औपैकं किम्? औपैकं ज्ञानं जनयति इति तदर्थतया अध्ययन विधिना विधीयते। ज्ञायते वा? क्षन्तव्यं। कर्मानुष्ठान औपैकत्वात् कर्मज्ञानं यथा कृत्वर्थं। कर्मज्ञानम् अस्ति किल, अस्मिन् कर्मणि इयं देवता, तत्र अस्मिन् अस्य कर्मणः इदं फलम् इति कर्तव्यता, इयम् इत्यादिकं ज्ञायते चेदेव कर्मानुष्ठानं कर्तुं शक्यते। तद्वत् देहातिरिक्त आत्मा अस्ति इति ज्ञायते चेदेव कर्मानुष्ठानं कर्तुं शक्यते। तदेव अत्र लिखति ज्योतिष्टोम यथा हि ज्योतिष्टोमादि वाक्य अध्ययनम् उपपादयति दृष्टेनैव अनुष्ठान औपैकं ज्ञानं जनयति। ज्योतिष्टोमादि वाक्य अध्ययनं क्रियते चेत् किं भवति? अनुष्ठान औपैकं ज्ञानं जन्यते। एवञ्च अध्ययन विधिः अनुष्ठान औपैकं यत् अर्थज्ञानं तदर्थत्वेन अध्ययनं विधत्ते। अध्ययनं कर्तव्यं। किमर्थं कर्तव्यम्? अर्थज्ञानार्थं कर्तव्यम्। अर्थज्ञानं किमर्थम्? अनुष्ठान औपैकम् अर्थज्ञानं यदस्ति तदर्थम् अध्ययन विधिः विधत्ते। तद्वत् अविनाशी वा अरे अयमात्मा इत्यादि वाक्यानामपि अध्ययन विधिरेव कर्मानुष्ठान उपयोगी आत्मज्ञानार्थतां विधत्ते। ज्ञायते वा? अध्ययन विधिरेव कर्मानुष्ठान उपयोगी यत् आत्मज्ञानं तदर्थं विधत्ते अध्ययन विधि। किं विधत्ते? अविनाशी वा अरे अयमात्मा इति वाक्य अध्ययनं विधत्ते। इदं वाक्यं किमर्थम् अध्येतव्यम्? आत्मज्ञानार्थम् अध्येतव्यम्। आत्मज्ञानं किमर्थं? कर्मानुष्ठानार्थं। ज्योतिष्टोमेन यजेत स्वर्गकामः इति वाक्यं किमर्थम् अध्येतव्यम्? अर्थज्ञानार्थम्। अर्थज्ञानं किमर्थम्? अनुष्ठानार्थं। तद्यदि प्रमाणान्तरेण आत्मनः शरीरादिविवेकः नैकान्ततः सिद्ध्यति ततः दृढविवेकप्रतिपादकानाम् उपनिषद्वाक्यानां विस्पष्टमेव फलम्। तत्र तद्यदि प्रमाणान्तरेण आत्मनः शरीरादिविवेकः नैकान्ततः सिद्ध्यति। शरीरादिविवेकः प्रमाणान्तरेण, अत्र शरीरविवेकः आत्मनः प्रमाणान्तरेणैव सिद्ध्यति किल। शरीरविवेकः आत्मनः प्रमाणान्तरेणैव सिद्ध्यति किल। किमर्थम् उपनिषदा वक्तव्यम् इदं सर्वं? देहातिरिक्तत्वम् आत्मनः अन्येन प्रमाणेनापि ज्ञायते। अवगतं वा? देहातिरिक्तत्वम् आत्मनः अन्येन प्रमाणेनापि ज्ञायते। बहु युक्तिभिः साध्यते किल, सर्वैरपि, वैशेषिकादिभिः सर्वैरपि साध्यते। परन्तु शरीरादिविवेकः न एकान्ततः सिद्ध्यति। तत्र न एकान्ततः नाम तत्र संशयविपर्यय
अभावसहिततया संशय विपर्यय अभावयुक्ततया न सिद्ध्यति न एकान्ततः सिद्ध्यति। अतः दृढविवेकप्रतिपादकानाम् उपनिषद्वाक्यानां विस्पष्टमेव फलं तत्र उच्यते। तर्हि फलम् उपनिषद्वाक्यानां फलं दृढविवेकप्रतिपादकत्वात्। अस्माभिः अन्येन प्रमाणेनापि देहातिरिक्तत्वम् आत्मनः उपपादयितुं शक्यते, परन्तु दृढविवेकः तत्र दार्ढ्येन भेदज्ञानं तावत् शास्त्रेणैव भवति, उपनिषदा एव भवति। अतएव सिद्धित्रये उक्तम् आनुमानिकीमपि आत्मसिद्धिम् अश्रद्दधानाः श्रौतीमेव तां श्रोत्रिया संगिरन्ते इति। अनुमानेन आत्मसिद्धिर्भवति किल चेत् श्रोत्रियाः तत्र श्रद्धां न कुर्वन्ति। तर्हि श्रोत्रियाः कुत्र श्रद्धां कुर्वन्ति? श्रौतीमेव तां श्रोत्रिया संगिरन्ते। वेदेनैव आत्मा देहाद्यतिरिक्तः इति ज्ञायते इति तदेव अत्र वदति। यथोक्तम् इत्याह नास्तिक्य निराकरिष्णुः आत्मा स्थितां भाष्यकृतत्रयुक्त्या दृढत्वमेतद्विषयः प्रबोधः प्रयाति वेदान्तनिषेवणेन। तत्र वेदान्तनिषेवणं नाम उपनिषद्वाक्यपठनेन पठनम् इत्यर्थः। उपनिषद्वाक्यपठनेन एतद्विषयः यः प्रबोधः, एतद्विषयकं यत् ज्ञानं तद् दृढत्वं प्रयाति, दार्ढ्यं प्रयाति इत्यर्थः। किमिति? नास्तिक्य निराकरिष्णुः आत्मा स्थिताम् आह। युक्त्या भाष्यकारः स्पष्टमस्ति। भाष्यकारः युक्त्या देहातिरिक्तम् आत्मानं साधितवान्, युक्त्या साधितवान्। भाष्यकारः नाम शबरस्वामी तत्र युक्त्या आत्मास्तित्वं साधितवान्, परन्तु तदानीमपि दार्ढ्यं न भवति, दार्ढ्यं संशयः भवत्येव। अतः दृढत्वमेतद्विषयः प्रबोधः प्रयाति वेदान्त निषेवणेन। एतद्विषयकं ज्ञानं कदा दृढं भवति? उपनिषद्वाक्य पठनेन इति। तत्र अतएव शाङ्करभाष्ये एकात्मनः शरीरे भावात् इत्यत्र शास्त्रादौ उक्तम् इत्युक्तं, शास्त्रप्रमुखे उक्तं। तत्र किम् अथातो धर्मजिज्ञासा इत्यत्रैव अतिरिक्तः आत्मा उक्तः इति। अथ तु अन्यतोपि सिद्ध्यति। ततः यथैव अन्यथापि कृतज्ञानसम्भवे अध्ययनोपात्त वेदवाक्यावगत कर्मस्वरूपाणामेव पुंसां कर्मसु अधिकारः। तत्र वदति यदि अन्यतोपि प्रमाणात् देहातिरिक्तः आत्मा सिद्ध्यति तथा अन्यथापि कृतज्ञानं सम्भवति किल, तर्हि अध्ययनोपात्त वेदवाक्यावगत कर्मस्वरूपाणामेव पुंसां कर्मसु अधिकारः इति मास्तु। लिखितपठनादिना कश्चन कर्तुस्वरूपं जानाति, तस्यापि अधिकारः भवतु कर्मानुष्ठाने। तर्हि भवता किम् उच्यते? न नियमपूर्वकम् अध्ययनोपात्त वेदवाक्य अवगत कर्मस्वरूपं येषाम् अस्ति तेषामेव अधिकारः इत्युच्यते। तद्वत् अध्ययनोपात्त उपनिषत् अध्ययनेन उपनिषद् अवगन्तव्या। तादृश उपनिषद्वाक्यावगत आत्मतत्त्वं येषां तेषामेव कृत्वानुष्ठाने उपयोगः इति अध्ययनविधिबलादेव कल्प्यते इति। एतावदस्तु। श्वः पश्यामः। श्वः सार्धपञ्चवादने श्वः महाभारतस्य कृते कोऽपि न आहूतवान् किल? अस्तु।